ॐ नारायणं परब्रह्म सर्वकारणकारणं प्रपेद्य वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराट्सुधानाथात्मानं मे सदावतु देवदेवेत्तमोपयद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गं भजरीश्वरः पालयेन्मामकं कर्म साफल्यं न प्रयच्छतु य एतद्वज्रकवचममेद्य वेङ्कटेशितु सायं प्रातपठिते नित्यं नृत्यं निर्भयः अच्युतानन्द गोविन्द विष्णो नारायणामृत रोगान् विनाशाय शेषान् आसुधन्वन्तरे हरिम् आरोग्यं दीर्घमायुष्यं बलं तेजोदियं श्रियं स्वभक्तेभ्यनुग्रन्थं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनादाय महाविष्णवे स्वाहा ॐ वासुदेवाय विद्महे सुदहस्ताय धीमहि तन्नो धन्वन्तरि प्रचोदयात्।